पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम् दत्तात्रेयस्मर्तृगामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रः दत्तात्रेयः समुत्थितः तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तं मयोपहूतः सम्प्राप्तः दत्तात्रेयमहामुने स्मर्तृगामी त्वमित्येतत् किंवदन्तीं परीक्षितुं मयाद्य संस्मृतोऽसि त्वम् अपराधं क्षमस्व मे दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभक्त्या वा सुभक्त्या वा यस्मरेन्मामनन्यधीः तदानीं तमुपागत्य ददामि तदभीप्सितम् दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम् यदिष्टं तद्वृणीष्व त्वं यत्प्राप्तोऽहं त्वया स्मृतः